अहमपि क्रीडितुं शक्नोमि। पश्यतु ते कियत् प्रसन्नाः सन्ति। हरि ओम्, अहं केतु अस्मि। समीपस्थस्य GHSS विद्यालयात् सर्वकारीय परिकल्पनयाः अहम् अत्र अस्मि। सर्वेषां बालकानां शिक्षा प्राप्तुं शक्यते। मम हस्ते प्रवेशकालस्य कागदानि सन्ति। कृपया तानि पूरयतु। पश्यतु, तत्र अस्माकं गीता महोदया। विद्यालयः? किं त्वं पश्यसि यत् अहं गन्तुं न शक्नोमि? मया सह कः मित्रतां कर्तुमिच्छति? यावत् कालं स्मर्तुं शक्नोमि तावत् अहं कदापि अस्मात् गृहात् बहिः न निर्गतवान्। एतादृशं चिन्ता मा कुरुता, मां भविष्यति। अहमपि च वयं भवन्तम् अस्माकम् एकः इव व्यवहारं करिष्यामः। एते मम छात्राः। एतत् खलु तव इष्टम्। अधुना किं विलम्बः? भो, तस्य कृते अधिकं पुस्तकानि क्रीणामः। इदानीं सा अपि अस्माकं मित्रं कृतं मन्यताम्। धन्यवादः मित्राणि। भवती कृपया कथयतु, अहं कदा सम्मिलितः भवेयम्?